प्राणाशरीरं गृहम् निद्रासमाधिस्थिति संसारपदयो प्रदक्षिणविधि स्तोत्राणि सर्वा गिरो यद् यद् कर्म करोमि तद् अखिलं वा करचरणकृतं वा कायजं कर्मजं वा श्रवणनयन जम्बा मानसं विहितं विहितं वा सर्वमेतत् क्षमस्व जय जय कर्णब्धे श्रीमहादेवसंकारबिन्दुसेयुक्तं नित्यं ध्यायन्ति यं योगिन कामदं मोक्षदं चैव ओङ्काराय नमो नमः

आगता सुसंतर्शना चिता बिंदुस्ता विद्या्रवन सर्व देवस्व भगवान श्रीशंबसदा सिंह निलगण मृत्युंजय महादेवाय नमो नमराधेश्वर महादेवाय नमोन्न शरण अन्तो नमस्कार

जनाका <laughs> सरा <laughs> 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 <laughs>